अथ पञ्चाधिकशततमः सर्गः। तथा तयोः संवदतोर्दुर्वासा भगवान् ऋषिः रामस्य दर्शनाकांक्षी राजद्वारमुपागमत्। सोऽभिगम्यतु सौमित्री मुवाच ऋषिसत्तमः, रामं दर्शय मे शीघ्रं पुरा मेऽर्थोऽति वर्तते। मुनेस्तु भाषितं श्रुत्वा लक्ष्मणः परवीरः अभिवाद्य महात्मानं वाक्यमेतदुवाचः। किं कार्यं ब्रूहि भगवन्, कोऽयि हर्थः, किं करोम्यहं, व्यग्रो हि राघवो ब्रह्मन् मुहूर्तं परिपाल्यताम्। तच्छ्रुत्वा ऋषिशार्दूलः क्रोधेन कलुषीकृतः उवाच लक्ष्मणं वाक्यं निर्दहन्निव चक्षुषा। अस्मिन् क्षणे मां सौमित्रे रामाय प्रतिवेदय, अस्मिन् क्षणे मां सौमित्रे न निवेदयते यदि विषयं त्वां पुरं चैव शपिष्ये राघवं तथा। भरतं चैव सौमित्रे युष्माकं याच सन्ततिः, नहि सक्ष्याम्यहं भूयो मन्युं धारयितुं हृदि। तच्छ्रुत्वा घोरसङ्काशं वाक्यं तस्य महात्मनः, चिन्तयामास मनसा तस्य वाक्यस्य निश्चयम्। एकस्य मरणं मेस्तु मा भूत् सर्वविनाशनम् इति बुद्ध्या विनिश्चित्य राघवायान्यवेदयत्। लक्ष्मणस्य वचः श्रुत्वा रामः कालं विसृज्य च निःसृत्य त्वरितो राजा अत्रेः पुत्रं ददर्शः। सोऽभिवाद्य महात्मानं ज्वलन्तमिव तेजसा, किं कार्यमिति काकुत्स्थः कृताञ्जलिरभाषत। तद्वाक्यं राघवेणोक्तं श्रुत्वा मुनिवरः प्रभु प्रत्याह रामं दुर्वासाः श्रूयतां धर्मवत्सल। अद्य वर्षसहस्रस्य समाप्तिर्मम राघव, सोऽहं भोजनमिच्छामि यथा सिद्धं तवानघ। तच्छ्रुत्वा वचनं राजा राघवः प्रीतमानसः भोजनं मुनिमुख्याय यथासिद्धमुपाहरत्। स तु भुक्त्वा मुनिश्रेष्ठ तदन्नममृतोपमं साधुरामेति सम्भाष्य स्वमाश्रममुपागमत्। तस्मिन् गते मुनिवरे स्वाश्रमं लक्ष्मणाग्रजः, संस्मृत्य कालवाक्यानि ततो दुःखमुपागमत्। दुःखेन च सुसन्तप्तः स्मृत्वा तद्घोरदर्शनम्। अवाङ्मुखो दीनमना व्याहर्तुं न शशाकः, ततो बुद्ध्या विनिश्चित्य कालवाक्यानि राघवः। नैतदस्तीति निश्चित्य तूष्णीमासीन्महायशाः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे पञ्चोत्तरशततमः सर्गः।